गणान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् गणादीन् पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निजृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम ददंगलशारादं कर्षे अम्बपूर्णकलशमादाय कलशं गन्धाक्षतः पत्रः पुष्पैः अभ्यर्च्य ओम कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्रसितो ब्रह्मा मध्ये मातृगुणात्मृतः कृतो दागरसर्वे सप्तद्वीपा वसुन्धरः ऋग्वेदो अथर्ववेदो सामवेदो अथर्वणः अङ्गैश्च सहिताः सर्वे कलशां समाश्रिताः आयान्त देवताः पूजयार्थं धृतक्षयकारकाः ओम गंगे यमुने चैव कृष्णे गोदावरी सरस्वते नर्मदे सिन्धुकावेरी जलेऽस्मिन् नदीकुरो तज्जलेन गायत्री मन्त्रेण प्रोक्षयेत् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपोर्जत्रसमत ब्रह्मा भूर्भुवस्वरम् आत्मानं प्रोक्षयेत् अपवित्रो वा सर्वावस्थां गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तर शुचिः शुचीव शुचीव शुची भव ओम शङ्कार्चनं कुर्यात् शङ्कस्य गन्धाक्षतः पत्रः पुष्पैरभ्यर्च्य शङ्खमूले परब्रह्मणमावाहयामि शङ्काग्रे सरस्वतीमावाहयामि गन्धस्य वर्णमावाहयामि ओम इमं मे वर्णमध्याचमूलया कामसराचके ब्रह्मणः तत्त्वाय मदादशात् प्रवशेः वर्णममावाहयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ओम पाञ्चन्याग्नि भामानन्दं तन्नो शङ्खः प्रचोदयात् ओम शङ्कोदकेन पूजा द्रव्याणि प्रोक्षयेत् ओम पवमानस्वर्चनः पवित्रेण विचर्षणे यः पूजा सुपुनातमः पुनन्दमनमहोदय पुनन्दु विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहिम शुक्रेण देवदीध्यते अग्ने कृत्वा कृतवं पुनः यस्ते पवित्रमस्तुषि अग्ने विदमन्तर ब्रह्मदेन पुनीमहे उभाभ्यां देवदः पवित्रेण नवेनसा इदं ब्रह्मपुनीमहे वैश्वादेवी पुनति देव्यागाः यस्यै पक्वीत्वो विदुक्ताः वैश्वानरो भीम्रः पुनादो वासप्राणेनेश्वरमयो भोः ज्यावा पृथिवी भयदाभयोभिः ऋतावरै यज्ञेन पुनीताम् बृहदस्सर्वभिः वर्षिष्ठेदर्भिः अग्नेः दक्षे पुनाहिम येन देवा पुनतः येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणः इदं ब्रह्म पुनीमहि सोमसुस्ता वर्णा समीच्या इमो राजा ब्रह्मणाभिः जातवेदः भोज्यन्तमादुः ओम शान्ति शान्ति शान्तिः ओम ध्यानम् ओम
गणानान्त्वा गणपतिकम् अवामहे कविम् कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणस्पद आनशृण्वन्नोतिविश्वेतसादनम् ओम् एकदन्ताय विद्महे वक्रतुण्डाय महे तन्नो सन्ति प्रचोदयात् ओम् भोः महागणपतिमावाहयामि ओम् भुवः महागणपतिमावाहयामि ओम् सुवः महागणपतिमावाहयामि ओम् भूर्भुवस्वः महागणपतिमावाहयामि महागणपते नमः ध्यायामि ध्यान् समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनानन्तरे प्रथमेन शुद्धोदक स्नानम् हर नमः पार्वतीपतये महादेव ओम आपोहिष्ठमयो भुवः दानवोऽस्ते तुलाना महेगणागच्छते यो वश्वनोदः लक्ष्यभादेवः उदरे नवमानः तस्मारङ्गमनवो यत्तच्छयायन्वः आपो जनयनाशनः शुद्धोदकस्नानम् समर्पयामि ओम क्षीरोदकस्नानम् हर हर नमः पार्वतीपते हर महादेव जय बोलो गणेश महाराज की ओम आप्यायस समेतत् विश्वतः सोमरश्मिम् भवावाचसङ्गते ओम क्षीरेण स्नपयामि ओम शान्तिः ओम क्षीरोदकस्नानम् समर्पयामि क्षीरोदकस्नानानन्तरे शुद्धोदकस्नानम् ओम् हिरण्यवर्णशुचिभावकाः यासुराधः गन्धर्वो यासुरेन्द्रः अग्निम्याकरवन्दरे विरूपास्तारावनिर्गश्चूना बन्धु ओम् शान्तिः अथ दधिस्नानम् हर नमः पार्वतीपते हर महादेव ओम् दधिक्रावण्णो अकादिशम् ज्येष्णारस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितादिशत् दध्नास्नवयामि ओम् धरिक्रावण्णो अकादिशम् ज्येष्णारस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितादिशत् दध्नास्नवयामि दधिस्नानानन्तरे शुद्धोदकस्नानम् ओम् यासागम् राजावरणो यातिमध्ये सत्यानृतपश्चम् धनानाः मधुश्चतश्चो यापावकास्तार आपजग्रस्यो न भवन्तु ओम् शान्तिः ओम् अथ आज्य मधु शर्क्रोदकस्नानम् हर नमः पार्वतीपते हर महादेव ओम् शुक्रमदर्जोदे रजते ज्योते देवोऽवस्तमिदोः पुनः तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मभिः आज्येन स्नपयामि ओम् मधुवातारुदायते मधुक्षरन्दसिन्धवः माध्वेर्नः सन्तोषसुतेः मधुनक्तमतोषसे मधुमत्पात्वकम् रजः मधुज्जोरस्वनपितः मधुमान्नो वनस्पतिर्मधुर्मागम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः मधुना स्नपयामि ओम् स्वादत्ववत्सदिव्याय जन्महे स्वादरिन्द्राय सहवे सुनाम्ने स्वादर्मित्राय वरुणाय वायुवे बृहस्पतये मधुर्मागमदाभ्यः शर्क्रया स्नपयामि ओम् शान्तिः ओम् ततः शुद्धोदकस्नानम् यासाम् देवादिकृण्यते पश्चिम्याम् अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् वैसोन्दन्ति शुक्रास्तान आपजग्रस्यो न भवन्तु ओम् शान्तिः ओम् अथ गन्धोदक पुष्पोदक भिल्लोदकस्नानम् ओम् गन्धद्वाराम् दुरादर्श नित्यपुष्टाङ्गधीशनीम् ईश्वरेकम् सर्वभूतानाम् ताविहोपह्वहे श्रियम् दिव्यगन्धम् समर्पयामि गन्धद्वारान्दुरादर्श नित्यपक्षाञ्जलिशनीम् ईश्वरेकम् सर्वभूतानाम् ताभिहोपह्वहेत्रम् गन्धोदकेन स्तपयामि योपाम् पुष्पम् वेद
पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति ओम नमो व्रातपतये नमो धनपतये नमः प्रपदपतये नमस्तेस्तु लम्बोदराय विद्यविनाशिने एकदन्ताय शिवसुताय श्री वरदमूर्ते नमो नमः महागणपते नमः बिल्वोदकस्नानं समर्पयामि ततः शुद्धोदकस्नानम् ओम ददङ्कलशारादङ्कलशे अम्बपूर्णकलशमादाय कलशं गन्धाक्षतः पत्रः पुष्पैः अभ्यर्च्य ओम कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्रसितो ब्रह्मा मध्ये मातृगुणाकृतः कृतो सागरसर्वे सप्तद्वीपा वसुन्धरः ऋग्वेदो अथैर्वेदो सामवेदो अथर्वणः अङ्गैश्च सहिताः सर्वे कलशां समाश्रिताः आयान्त देवताः पूजयार्थं धृतक्षयकारकाः ओम गंगे यमुने चैव कृष्णे गोदावरी सरस्वते नर्मदे सिंधु कावेरी जलेस्मिन् नदीकरो तज्जलेन गायत्री मन्त्रेण प्रोक्षयेत् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपोर्षत्रसामृतं ब्रह्म भूर्भुवस्वरम् आत्मानं प्रोक्षयेत् अपवित्रो वा सर्वावस्थां गतोऽपि वा स्मरेत् कुण्डलीकाक्षं सभाख्याभ्यन्तर शुचिः शुचीव शुचीव शुची भव ओम शंकार्चनं कुर्यात् शंकस्य गन्धाक्षतः पत्रः पुष्पैरभ्यर्च्य शंखमूले परब्रह्मणमावाहयामि शंकाग्रे सरस्वतीमावाहयामि गन्धस्य वर्णमावाहयामि ओम इमं मे वर्णमध्याचमया रामसराचके ब्रह्मणः तत्त्वाय मदादशात् प्रवशेः वर्णममावाहयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम पाञ्चन्याग्नि भावानन्दं तन्नो शंख प्रचोदयात् ओम शंखोदकेन पूजा द्रव्याणि प्रोक्षयेत् ओम पवमानस्वर्चनः पवित्रेण विचर्षणे यक्पुता सुपुनातमः पुनन्दमहोदय पुनन्द विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहिम शुक्रेण देवदीध्यते अग्ने कृत्वा कृतवं मृण यस्ते पवित्रमस्तुषि अग्ने विदमन्तर ब्रह्मदेव मुनिमहे उभाभ्यान्ते वृदः पवित्रेण नवेनसा इदं ब्रह्ममुनिमहे वैश्वादेवी भवति देव्यागाहाते यस्यै पत्नीत्वो विदुक्ताः अयावनसमाध्येषु वैगस्यानामतिमुदैन वैश्वानरो रश्मिर्भीम्रागुणादो वासप्राणेनेश्वरपयो भोः द्यावा पृथिवी पयसा पयोभिः ऋतावरै यज्ञेवा पुनीतान् मृगधस्तसुभिः वशिष्ठे दर्भिः अग्ने दक्षे पुनायम येन देवा अपनतः येनापो दिव्यदशः तेन दिव्येन ब्रह्मण इदं ब्रह्मपुरीमहि सोमसुस्ता वर्णासमीच्या इमो राजा ब्रह्मणाभिः जातवेदः भोज्यन्तर्मादुः ओम शान्ति शान्ति शान्तिः ओम ध्यानम् ओम गणान्त्वा गणपतिगं भवामहे कविं कवीनाम् उपमश्रवस्तमं च कराजं ब्रह्मणस्पद आनशृण्वन्नोदिविश्वेदसादनम् ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम भोः महागणपतिमावाहयामि ओम भुवः महागणपतिमावाहयामि ओम सुवः महागणपतिमावाहयामि ओम भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपते नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनते प्रथमेन शुद्धोदक स्नानम् ओम हर नमः पार्वतीपतये महादेव ओम आपोहिष्ठमयो भुवः पानवोर्जे तुलाना महेगणाजक्तः यो वश्वनोदः लक्ष्यभादेवः उदरे नवमानः तस्मारङ्गमनमो यत्तक्षयायन्वः आपोजनेनाजनः शुद्धोदकस्नानं समर्पयामि ओम
అత క్షీరోదకస్నానం. హర హర నమ పార్వతీపదే హర మహదేవ. జై బోలో గణేష్ మహారాజ్ కి. ఓం ఆప్యాయ సమేత విశ్వతః సోమరష్ణయం భవాజసంగదే. ఓం క్షీరేణ స్నపయామి. ఓం శాంతి. ఓం క్షీరోదకస్నానం సమర్పయామి. క్షీరోదకస్నానానంతరే శుద్ధోదకస్నానం. ఓం హిరణ్యవర్ణ శుచిభావకాః యాసుజాతః గంధర్వో యాసురేంద్రః అగ్నిమ్యాకరవందరే విరూపాస్తారామనిర్గస్తూనాభవంతు. ఓం శాంతి. అత దధిస్నానం. హర నమ పార్వతీపదే హర మహదేవ. ఓం దరిగ్రావణ్ణో అకాదిశం జ్యేష్ణోరస్తస్య వాజినః సురభినో ముఖాగరత్ప్రణ ఆయోగం చిదాలిషత్ దధ్నాస్నవయామి. ఓం దరిగ్రావణ్ణో అకాదిశం జ్యేష్ణోరస్తస్య వాజినః సురభినో ముఖాగరత్ప్రణ ఆయోగం చిదాలిషత్ దధ్నాస్నవయామి. దధిస్నానానంతరే శుద్ధోదకస్నానం. ఓం యాసాగం రాజావరణో యాది మధ్యే సత్యాకృతవత్సంధనానాః మధుశ్చతః యాపవకాస్కార ఆపజగ్రస్యోనాభవంతు. ఓం శాంతి. ఓం అద ఆజ్య మధు సత్రోదకస్నానం. హర నమ పార్వతీపదే హర మహాదేవ్. ఓం శుక్రమజర్జోదే రచతే జ్యోతి దేవోవస్తమిదో పునః తచ్చిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మభిః ఆజ్యేన స్నపయామి. ఓం మధువాతారుతాయతే మధుక్షరందసింధవః మాధ్వేర్నః సంతోషసదేః మధునక్తమదోషధే మధుమత్పాత్వగం రజః మధుజ్జోరస్వనపినః మధుమాన్నో వనస్పధర్మధర్మాగం అస్తు సూర్యః మాధ్వేర్గావో భవంతు నః మధునా స్నపయామి. ఓం స్వాదస్వవత్స దివ్యాయ జన్మనే స్వాదరింద్రాయ సహవే సునామ్నే స్వాధర్మిత్రాయ వరుణాయ వాయువే బృహస్పతయే మధుమాగమరాభ్యః శర్కరయా స్నపయామి. ఓం శాంతి. ఓం తతః శుద్ధోదకస్నానం. యాసాం దేవాదికృణ్ణతి పశ్చిమ్యాన్ అంతరిక్షే బహుదా భవంతే యాః పృథివీం పరిసృంధంతే శుక్రాస్తాన ఆపజస్యోనా భవంతు. ఓం శాంతి. ఓం అత గంధోదక పుష్పోదక భిల్లోదక స్నానం. ఓం గంధద్వారాం దురాదర్శ నిత్యవష్టాంగీషణీం ఈశ్వరేగం సర్వభూతానాం తావిహోపక్వహేత్రియం దివ్యగంధం సమర్పయామి. గంధద్వారాంధ్రాదర్శ నిత్యవక్షాంజలీషణీం ఈశ్వరేగం సర్వభూతానాం తావిహోపక్వహేత్రం గంధోదకేన స్థపయామి. యోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి. చంద్రమావః పుష్పం పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి. ఓం నమో వ్రాతపతయే నమో గుణపతయే నమః ప్రపదపతే నమస్తేస్తు లంబోదరాయ విఘ్నవినాశినే ఏకదంతాయ శివసుతాయ శ్రీ వరదమూర్తే నమో నమః. మహాగణపతే నమః. బిల్వోదకస్నానం సమర్పయామి. తతః శుద్ధోదకస్నానం. ఓం దదంగకలశారాధం కలశే అంబపూర్ణకలశమాదాయ కలశం గంధాక్షతః పత్రః పుష్పైః అభ్యర్చ. ఓం కలశస్య ముఖే విష్ణుః కంఠే రుద్రసమాశ్రితాః మూలే తత్రసిదో బ్రహ్మ మధ్యే మాతృగుణాకృతాః కృతో సాగర సర్వే సప్తద్వీపా వసుంధరः ఋగ్వేదో అథైర్వేదో సామవేదో అథర్వణः అంగైశ్చ సహితాः సర్వే కలశాం సమాశ్రితాः ఆయాంతు దేవతాः పూజయార్థం ధృతక్షయకారకాः. ఓం గంగే యమునే చైవ కృష్ణే గోదావరి సరస్వతే నర్మదే సింధు కావేరి జలే నదికరో తజ్జలేన గాయత్రీ మంత్రేణ ప్రోక్షయేత్. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపోర్జత్రసామత బ్రహ్మ భూర్భువస్సురం ఆత్మానం ప్రోక్షయేత్. అపవిత్రపవిత్రో వా సర్వావస్థాం గతోపి వా స్మరేత్ పుండరీకాక్షం సభాఖ్యాభ్యంతర శుచిః శుచీభవ. ఓం
शङ्कार्चनं कुर्यात् शङ्कस्य गन्धाक्षतः पत्रः पुष्पैरभ्यश्च शङ्खमूले परब्रह्मणमावाहयामि शङ्काग्रे सरस्वतीमावाहयामि गङ्गस्य वर्णमावाहयामि ॐ इमं मे वर्णमध्याचमणया रामसराजके ब्रह्मणः तत्त्वाय मदादशात् प्रवशेः वर्णममावाहयामि ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ पाञ्चन्याग्नि भामानन्दं तन्नो शङ्खः प्रचोदयात् ॐ शङ्कोदकेन पूजा द्रव्याणि प्रोक्षेत् ॐ पवमानस्ववर्चनः पवित्रेण विचर्षणे यः पूता सुपुनातमः पुनन्दमनोदय पुनन्द विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहिम शुक्रेण देवदीध्यते अग्ने कृत्वा कृतवं मृण यस्ते पवित्रमस्तुषे अग्ने विष्णुमन्तर ब्रह्मदेन पुनीमहे उभाभ्यान्ते वृदः पवित्रेण नवेनता इदं ब्रह्मपुनीमहे वैश्वादेवी पुनति देव्यागाहादे यस्ते हि पत्वीतो विदुपुत्राः अयावरसमान्येषु वैद्यस्यावामतिमदैन वैश्वानरो रश्मिर्भीम्रः पुनादो वासप्राणेनेश्वरमयो भोः ज्यावा पृथिवी पयसापयोभिः ऋतावरै यज्ञेवा पुनीतां मृगदस्तभिः वशिष्ठे देवभिः अग्ने दक्षे पुनायम येन देवा अपनतः येनापो दिव्यशः तेन दिव्येन ब्रह्मण इदं ब्रह्मपुरीमहि सोमसुस्ता वर्णासमीच्या इमो राजा ब्रह्मणाभिः जातवेदः भोज्यन्ता पुनादो ॐ शान्ति शान्ति शान्तिः ॐ ध्यानम् ॐ गणानान्त्वा गणपतिगम् अवामहे कविम् कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणस्पद आनशृण्वन्नोतिविश्वेतसादनम् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ भोः महागणपतिमावाहयामि ॐ भुवः महागणपतिमावाहयामि ॐ सुवः महागणपतिमावाहयामि ॐ भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपते नमः ध्यायामि धान् समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनन्तरे प्रथमेन शुद्धोदक स्नानम् ॐ हर नमः पार्वतीपतये महादेव ॐ आपोहिष्ठमयो भुवः पानवोर्ते तुलाना महेगणाजक्तः यो वश्वनोदः लक्ष्यभादेवः उददेवमानः तस्मारङ्गमनवो यत्तक्षयागन्वः आपो जनयनाशनः शुद्धोदकस्नानम् समर्पयामि ॐ क्षीरोदकस्नानम् हर हर नमः पार्वतीपते हर महादेव जय बोलो गणेश महाराज की ॐ आप्याय समेतत् विश्वतः सोमरश्मिम् भवावाचसङ्गते ॐ क्षीरेण स्नपयामि ॐ शान्तिः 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 ॐ क्षीरोदकस्नानम् समर्पयामि क्षीरोदकस्नानानन्तरे शुद्धोदकस्नानम् ॐ हिरण्यवर्णश्रुतिभावकाः यासुरालः गणपो यासुरेन्द्रः अग्निम्याधरवन्दरे विरूपात्तारामनिर्गस्तु नावन्तु ॐ शान्तिः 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 अथ दधिस्नानम् हर नमः पार्वतीपते हर महादेव ॐ दधिक्रावण्णो अकादिशम् ज्येष्णोरस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितालिषत् दध्नास्मवयामि ॐ धरिक्रावण्णो अकादिशम् ज्येष्णोरस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितालिषत् दध्नास्मवयामि दधिस्नानानन्तरे शुद्धोदकस्नानम् ॐ यासागम् राजावरणो यादिमध्ये सत्याग्रहपश्चम् जनानाम् मधुश्चतश्चो यापावकास्तार आपजग्रस्यो न भवन्तु ॐ शान्तिः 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 ॐ
ఓం అద ఆజ్య మధు శత్రోదకస్నానం హర నమ పార్వతీపదే హర మహాదేవ్ ఓం శుక్రమజర్జోదే రసదే జ్యోతి దేవోవస్తమిదో పునః తచ్చిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మభిః ఆజ్యేన స్నపయామి ఓం మధువాతారుతాయతే మధుక్షరందసిందవః మాధ్వేర్నః సంతోషసదేః మధునక్తమతోషధి మధుమత్పాత్వకం రజః మధుజ్జోరస్వనపినః మధుమాన్నోనస్వధర్మధర్మాగం అస్తు సూర్యః మాధ్వేర్గావో భవంతు నః మధునా స్నపయామి ఓం స్వాదత్వవత్స దివ్యాయ జన్మనే స్వాదరింద్రాయ సహవేతునామ్నే స్వాధర్మిత్రాయ వరుణాయ వాయువే బృహస్పతయే మధుమాగమరాభ్యః శర్కరయా స్నపయామి ఓం శాంతి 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 ఓం తతః శుద్ధోదకస్నానం యాసాం దేవాదికృణ్యతే పశ్చిమ్యాన్ అంతరిక్షే బహుదా భవంతే యాః పృథివీం పరిసృంధంతే శుక్రాస్తాన ఆపగజ్జస్యో న భవంతు ఓం శాంతి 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 ఓం అథ గంధోదక పుష్పోదక భిల్లోదక స్నానం ఓం గంధద్వారాం దురాదర్శ నిత్యవష్టాంగదీశనీం ఈశ్వరేగం సర్వభూతానాం తావిహోపక్వహేశ్రియం దివ్యగంధం సమర్పయామి గంధద్వారాంధ్రాదర్శ నిత్యవక్షాంజలీశనీం ఈశ్వరేగం సర్వభూతానాం తావిహోపక్వహేశ్రియం గంధోదకేన స్తపయామి యోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి చంద్రమావా పుష్పం పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి ఓం నమో వ్రాతపతయే నమో గణపతయే నమః ప్రబలపతే నమస్తేస్తు లంబోదరాయ విఘ్నవినాశినే ఏకదంతాయ శివసుతాయ శ్రీ వరదమూర్తే నమో నమః మహాగణపతే నమః బిల్వోదకస్నానం సమర్పయామి తతః శుద్ధోదకస్నానం ఓం దదంకలశారాధం కలశే అంబపూర్ణకలశమాదాయ కలశం గంధాక్షతః పత్రః పుష్పైః అభ్యర్చ ఓం కలశస్య ముఖే విష్ణుః కంఠే రుద్రసమాశ్రితాః మూలే తత్రసిదో బ్రహ్మ మధ్యే మాతృగుణాకృతాః కృశోదాగర సర్వే సప్తద్వీపా వసుంధరः ఋగ్వేదో అథర్వవేదో సామవేదో అథర్వణः అంగైశ్చ సహితాः సర్వే కలశాం సమాశ్రితాः ఆయాంత దేవతాः పూజయార్థం ధృతక్షయకారకాः ఓం గంగే యమునే చైవ కృష్ణే గోదావరి సరస్వతే నర్మదే సింధు కావేరి జలే నదికరో తజ్జలేన గాయత్రీ మంత్రేణ ప్రోక్షేత్ ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్ ఓం ఆపోర్షద్రసామత బ్రహ్మ భూర్భువస్సురం ఆత్మానం ప్రోక్షేత్ అపవిత్రో వా సర్వావస్థాం గతోపి వా స్మరేత్ పుండరీకాక్షం సభాఖ్యాభ్యంతర శుచిః శుచీవ శుచీవ శుచీభవ ఓం శంకార్చనం కుర్యాత్ శంకస్య గంధాక్షతః పత్రః పుష్పైరభ్యర్చ శంఖమూలే పరబ్రహ్మణమావాహయామి శంకాగ్రే సరస్వతిమావాహయామి గంగస్య వర్ణమావాహయామి ఓం ఇమం మే వర్ణమధ్యాచూడయా రామసరాచకే బ్రహ్మణా తత్వాయ మదాదశాచ ప్రవశేః వర్ణమమావాహయామి ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్ ఓం పాంచన్యాగ్ని భామాన తన్నో శంఖ ప్రచోదయాత్ ఓం శంఖోదకేన పూజా ద్రవ్యాన్ని ప్రోక్షేత్ ఓం పవమాన సువర్చనః పవిత్రేణ చర్చని యః సుపునాతమ పునంద మనోదయ పునంద విశ్వాయవః జాతవేదః పవిత్రవత్ పవిత్రేణ పునాయిమ శుక్రేణ దేవదీజ్యతే అగ్నే కృష్వాకృతం మృణ యస్తే పవిత్రమస్తి అగ్నే విషమంతర బ్రహ్మదేన పునీమహే ఉభాభ్యాంతే వృధః పవిత్రేణ సమేత ఇదం బ్రహ్మపునీమహే వైశ్వాదేవి పునతి దేవ్యారాహాదే యస్యై పత్వీతో విదుఃఖాః అయావరసమాదేశు గస్యానామతిమదైన వైశ్వానరో భీమ్రా పునాదు వాస ప్రాణేనేశ్వర వయోభోః జ్యావా పృథివీ పయసా పయోభిః వృతావరై యజ్ఞేమా పునీదాం బృహదస్తసుభిః వర్షిష్ఠే దర్భిః అగ్నే దక్షే పునాయిమ
येन दैवा अपनतः येनापो दिव्यशः तेन दिव्येन ब्रह्मण इदं ब्रह्म परिमहि सोमसुस्ता वर्णा समीक्षा यमो राजा ब्रह्मणादि जातवेदः भोज्यन्तमादुः ॐ शान्ति शान्ति शान्तिः ॐ ध्यानम् ॐ गणान्त्वा गणपतिगं भवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणस्पद आनशृण्वन्नोदिविश्वेतसादनम् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ भोः महागणपतिमावाहयामि ॐ भुवः महागणपतिमावाहयामि ॐ सुवः महागणपतिमावाहयामि ॐ भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपते नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनोर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनते प्रथमेन शुद्धोदक स्नानम् हर नमः पार्वतीपतये महादेव ॐ आपोहिष्ठमयो भुवः पानवोर्जे तुलाना महेगणाजक्तः यो वश्वनोदः लक्ष्यभार्ये नमः उदरे नवमानः तस्मारङ्गमनमो यत्तक्षयाय जन्मः आपोजनेनाजनः शुद्धोदकस्नानम् समर्पयामि ॐ क्षीरोदकस्नानम् हर हर नमः पार्वतीपते हर महादेव जय बोलो गणेश महाराज की ॐ आप्यायस समेतत् विश्वतः सोमरश्मिम् भवावाचस सङ्गते ॐ क्षीरेण स्नपयामि ॐ शान्तिः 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 ॐ क्षीरोदकस्नानं समर्पयामि क्षीरोदकस्नानानन्तरे शुद्धोदकस्नानम् ॐ हिरण्यवर्णश्रुतिभावकाः यासुजातः गजो यासुरेन्द्रः अग्निम्याघरवन्दरे विरूपात्तारामनिर्गस्योना भवन्तु ॐ शान्तिः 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 अथ दधिस्नानम् हर नमः पार्वतीपते हर महादेव ॐ दधिक्रावण्णो अकादिशम् ज्येष्णोरस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितादिशत् दध्नास्नवयामि ॐ धरिक्रावण्णो अकादिशम् ज्येष्णोरस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितादिशत् दध्नास्नवयामि दधिस्नानानन्तरे शुद्धोदकस्नानम् ॐ यासागम् राजावरणो यादिमध्ये सत्यानपश्चन्धनानाम् मधुश्चतश्चो यापावकास्तार आपजग्रस्यो न भवन्तु ॐ शान्तिः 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 ॐ अथ आज्य मधु शर्क्रोदकस्नानम् हर नमः पार्वतीपते हर महादेव ॐ शुक्रमजर्ज्योते रजते ज्योते देवो अवस्तमिदोः पुनः तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मभिः आज्येन स्नपयामि ॐ मधुवातारुतायते मधुक्षरन्दसिन्धवः माध्वेर्नः सन्तोषसुधेः मधुनक्तमतोषधे मधुमत्पात्वकम् रजः मधुज्जोरस्वनपितः मधुमान्नोनस्वधर्मधर्मागम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः मधुना स्नपयामि ॐ स्वादत्ववत्सदिव्याय जन्मये स्वादरिन्द्राय सहवे सुनाम्ने स्वाधर्मित्राय वरुणाय वायुवे बृहस्पतये मधुरमागमराभ्यः शर्करया स्नपयामि ॐ शान्तिः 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 ॐ ततः शुद्धोदकस्नानम् यासाम् देवादिप्रण्यते पश्चिम्याम् अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् वैसोन्दन्ति शुक्रास्तान आपजग्रस्यो न भवन्तु ॐ शान्तिः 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 ॐ अथ गन्धोदक पुष्पोदक भिल्लोदकस्नानम् ॐ गन्धद्वाराम् दुरादर्श
नित्यावष्टाङ्गधीशनीम् ईश्वरेकम् सर्वभूतानाम् ताविहोपह्वहे श्रियम् दिव्यगन्धम् समर्पयामि गन्धद्वारान्दरादर्शाम् नित्यावष्टाङ्गधीशनीम् ईश्वरेकम् सर्वभूतानाम् ताविहोपह्वहे श्रियम् गन्धोदकेन स्तवयामि योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावः पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति ओम् नमो राजपतये नमो गणपतये नमः प्रबलपते नमस्तेस्तु लम्भोधराय विद्यविनाशिने एकदन्ताय शिवसुताय श्री वरदमूर्ते नमो नमः महागणपते नमः बिल्वोदकस्नानम् समर्पयामि ततः शुद्धोदकस्नानम् ओम ददङ्कलशारादङ्कलशे अम्बपूर्णकलशमादाय कलशम् गन्धाक्षतः पत्रः पुष्पैः अभ्यर्च्य ओम कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्रसितो ब्रह्मा मध्ये मातृगुणाकृतः कृशो सागरसर्वे सप्तद्वीपा वसुन्धरः ऋग्वेदो अथैर्वेदो सामवेदो अथर्वणः अंगैश्च सहिता सर्वे कलशां समाश्रिताः आयान्त देवताः पूजयार्थं धृतक्षयकारकाः ओम गंगे यमुने चैव कृष्णे गोदावरी सरस्वते नर्मदे सिन्धु कावेरी जलेऽस्मिन् नदीकृ तज्जलेन गायत्री मन्त्रेण प्रोक्षेत् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपोर्जत्रसमत ब्रह्मा भूर्भुवस्वरम् आत्मानं प्रोक्षेत् अपवित्रपवित्रो वा सर्वावस्थां गतोऽपि वा स्मरेत् पुण्डरीकाक्षम् सभाख्याभ्यन्तर शुचिः शुचीव शुचीव शुची भव ओम शङ्कार्चनं कुर्यात् शङ्कस्य गन्धाक्षतः पत्रः पुष्पैरभ्यश्च शङ्खमूले परब्रह्मणमावाहयामि शङ्काग्रे सरस्वतीमावाहयामि गन्धस्य वर्णमावाहयामि ओम इमं मे वर्णमध्याचमूलया कामसराचके ब्रह्मणः तत्त्वाय मदादशात् प्रवशेः वर्णममावाहयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ओम पाञ्चन्याग्नि भामानन्दं तन्नो शङ्खः प्रचोदयात् ओम शङ्खोदकेन पूजा द्रव्याणि प्रोक्षेत् ओम पवमानस्वर्चनः पवित्रेण विचर्षणे यः पूता सुपुनातमः पुनन्दमनमहोदय पुनन्दु विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहिम शुक्रेण देवदीध्यते अग्ने कृत्वा कृतवं पुनः यस्ते पवित्रमस्तुषि अग्ने विरतमन्तर ब्रह्मदेन पुनीमहे उभाभ्यान्तेन वृदः पवित्रेण नवेनसा इदं ब्रह्म पुनीमहे वैश्वादेवी पुनति देव्यागाः यस्यै पत्नीत्वो विदुक्ताः वैश्वानरो भीम्रः पुनादो वासप्राणेनेश्वरमयो भोः ज्यावा पृथिवी पयसापयोभिः ऋतावरै यज्ञेवा पुनीताम् बृहदस्तभिः वर्षिष्टे दर्भिः अग्ने दक्षे पुनायम येन देवा अपनतः येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणः इदं ब्रह्म पुनीमहि सोमसुस्ता वर्णा समीच्या इमो राजा ब्रह्मणाभिः जातवेदः भोज्यन्तमादुः ओम शान्ति शान्ति शान्तिः ओम ध्यानम् ओम गणान्त्वा गणपतिगम् भवामहे कविम् कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणस्पद आनशृण्वन्नोतिविश्वेतसादनम् ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ओम भोः महागणपतिमावाहयामि ओम भुवः महागणपतिमावाहयामि ओम सुवः महागणपतिमावाहयामि ओम भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपते नमः ध्यायामि धान् सर्पयाम् आवाहयामि आसनं समर्पयामि पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनानन्तरे प्रथमेन शुद्धोदक स्नानम् ओम हर नमः पार्वतीपतये महादेव ओम आपोहिष्ठमयो भुवः
సమర్పయామి. ఓం క్షీరోదకస్నానం. హర హర నమ పార్వతీపదే హర మహదేవ. జై బోలో గణేష్ మహారాజ్ కి. ఓం ఆప్యాయత సమేత విశ్వతః సోమరష్ణయం భవావాచసంగదే. ఓం క్షీరేణ స్నపయామి. ఓం శాంతి. ఓం క్షీరోదకస్నానం సమర్పయామి. క్షీరోదకస్నానానంతరే శుద్ధోదకస్నానం. ఓం హిరణ్యవర్ణ శుచిభావకాః యాసురాధః గంధర్వో యాసురేంద్రః అగ్నిమ్యాకరవందరే విరూపాస్తారావనిర్గస్తూనాబంధు. ఓం శాంతి. అత దధిస్నానం. హర నమ పార్వతీపదే హర మహదేవ. ఓం దరిక్రావణ్ణో అకాదిశం జ్యేష్ణోరస్య వాజినః సురభినో ముఖాగరత్ప్రణ ఆయోగం చిదారిషద్ దధ్నాస్నవయామి. ఓం ధరిక్రావణ్ణో అకాదిశం జ్యేష్ణోరస్య వాజినః సురభినో ముఖాగరత్ప్రణ ఆయోగం చిదారిషద్ దధ్నాస్నవయామి. దధిస్నానానంతరే శుద్ధోదకస్నానం. ఓం యాసాగం రాజావరణో యాది మధ్యే సత్యాగ్రహవత్సంధనానాం మధుశ్చతశో యాపవకాస్కార ఆపజగ్రస్యో నాభవంతు. ఓం శాంతి. ఓం అద ఆజ్య మధు శర్కోదకస్నానం. హర నమ పార్వతీపదే హర మహాదేవ్. ఓం శుక్రమజర్జోదే రచతే జ్యోతి దేవోవస్తమిదో పునః తచ్చిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మభిః ఆజ్యేన స్నపయామి. ఓం మధువాతారుతాయతే మధుక్షరందసింధవః మాధ్వేర్నః సంతోషసదేః మధునక్తమతోషసే మధుమత్పాత్వకం రజః మధుజ్జోరస్సునప్పిదః మధుమాన్నో వనస్పతిర్మధుర్మాగం అస్తు సూర్యః మాధ్వేర్గావో భవంతు నః మధునా స్నపయామి. ఓం స్వాదస్వవత్స దివ్యాయ జన్మనే స్వాదరింద్రాయ సహవే సునామ్నే స్వాదర్మిత్రాయ వరుణాయ వాయువే బృహస్పతయే మధుర్మాగమరాభ్యః శర్కరయా స్నపయామి. ఓం శాంతి. ఓం తతః శుద్ధోదకస్నానం. యాసాం దేవాదివృణ్ణతి పశ్చిమ్యాన్ అంతరిక్షే బహుదా భవంతే యాః పృథివీం ప్రయసంధంతే శుక్రాస్తాన ఆపజగ్రస్యో న భవంతు. ఓం శాంతి. ఓం అత గంధోదక పుష్పోదక భిల్లోదక స్నానం. ఓం గంధద్వారాంధురాదర్శ నిత్యవష్టాంగదీశనీం ఈశ్వరేకం సర్వభూతానాం తావిహోపక్వహేశ్రియం దివ్యగంధం సమర్పయామి. గంధద్వారాంధురాదర్శ నిత్యవక్షాంజలీశనీం ఈశ్వరేకం సర్వభూతానాం తావిహోపక్వహేశ్రియం గంధోదకేన స్తపయామి. యోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి. చంద్రమా వా పుష్పం పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి. ఓం నమో వ్రాతపతయే నమో ధృణపతయే నమః ప్రపదపతే నమస్కృష్టు లంబోధరాయ విద్యవినాశినే ఏకదంతాయ శివసుతాయ శ్రీ వరదమూర్తే నమో నమః. మహాగణపతిర్మయ బిల్వోదకస్నానం సమర్పయామి. తతః శుద్ధోదకస్నానం. ఓం దదంకలశారాధం కలశే అంబపూర్ణకలశమాదాయ కలశం గంధాక్షతః పత్రః పుష్పైః అభ్యర్చ. ఓం కలశస్య ముఖే విష్ణుః కంఠే రుద్రసమాశ్రితాః మూలే తత్రసిదో బ్రహ్మ మధ్యే మాతృగుణాకృతాః కృశోదాగ్రసర్వే సప్తద్వీపా వసుంధరः ఋగ్వేదో అథైర్వేదో సామవేదో అథర్వణः అంగైశ్చ సహితాः సర్వే కలశాం సమాశ్రితాः ఆయాంతు దేవతాः పూజయార్థం ధృతక్షయకారకాः. ఓం గంగే యమునే చైవ కృష్ణే గోదావరి సరస్వతే
नर्मदे सिंधु कावेरी जले नदिकरो तज्जलेन गायत्री मंत्रेण प्रोक्षेत् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपोर्षत्रसामृतं ब्रह्म भूर्भुवस्वरम् आत्मानं प्रोक्षेत् अपवित्रो वा सर्वावस्थां गतोऽपि वा स्मरेत् कुण्डलीकाक्षं सभाख्याभ्यन्तर शुचिः शुचीव शुचीव शुची भव ओम शङ्कार्चनं कुर्यात् शङ्कस्य गन्धाक्षतः पत्रः पुष्पैरभ्यश्च शङ्खमूले परब्रह्मणमावाहयामि शङ्काग्रे सरस्वतीमावाहयामि गन्धस्य वर्णमावाहयामि ओम इमं मे वर्णमध्याचमया रामसराजके ब्रह्मणः तत्त्वाय मदादशात् प्रवशेः वर्णममावाहयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम पाञ्चन्याग्नि भावानन्दं तन्नो शङ्खः प्रचोदयात् ओम शङ्कोदकेन पूजा द्रव्याणि प्रोक्षेत् ओम पवमानस्वर्जनः पवित्रेण विचर्षणे यः पूजा सुपुनातमः पुनन्दमहोदय पुनन्द विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहिम शुक्रेण देवदीध्यते अग्ने कृत्वा कृतवं मृण यस्ते पवित्रमस्ति अग्ने विष्णुमन्तर ब्रह्मदेव पुनीमहे उभाभ्यान्ते वृदः पवित्रेण नवेनता इदं ब्रह्मपुनीमहे वैश्वादेवी पुनति देव्यागाहाते यस्यैः पत्वीत्वो विदुक्ताः अयावनकृतमाद्येषु वैगस्यानामतिमुदैन वैश्वानरो रश्मिर्भीम्रागुणादो वासप्राणेनैश्वरमयो भोः द्यावा पृथिवी पयसापयोभिः ऋतावरै यज्ञेवा पुनीताम् मृगधस्तसुभिः वशिष्टे दवभिः अग्ने दक्षे पुनायम येन दैवा अपनतः येनापो दिव्यदशः तेन दिव्येन ब्रह्मण इदं ब्रह्मपुरीमहि सोमसुस्तावरणा समीक्षा इमो राजा ब्रह्मणाभिः जातवेदः भोज्यन्तमादुः ओम शान्ति शान्ति शान्तिः ओम ध्यानम् ओम गणान्त्वा गणपतिगं भवामहे कविं कवीनाम् उपमश्रवस्तमं च कराजं ब्रह्मणस्पद आनशृण्वन्नोदिविश्वेदसादनम् ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम भोः महागणपतिमावाहयामि ओम भुवः महागणपतिमावाहयामि ओम सुवः महागणपतिमावाहयामि ओम भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपते नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनते प्रथमेन शुद्धोदक स्नानम् ओम हर नमः पार्वतीपतये महादेव ओम आपोहिष्ठमयो भुवः पानवोर्जे तुलाना महेगणाजक्तः यो वश्वनोदः लक्ष्यभादेवः उदरे नवमानः तस्मारङ्गमनमो यत्तक्षयायन्वः आपोजनेनाजनः शुद्धोदकस्नानं समर्पयामि ओम क्षीरोदकस्नानम् हर हर नमः पार्वतीपते हर महादेव जय बोलो गणेश महाराज की ओम आप्याय समेतत विश्वतः सोमरश्मिम् भवावाचसङ्घरे ओम क्षीरेण स्नपयामि ओम शान्तिः ओम क्षीरोदकस्नानं समर्पयामि क्षीरोदकस्नानानन्तरे शुद्धोदकस्नानम् ओम हिरण्यवर्णशुचिभावकाः यासुजातः गन्धर्वो यासुरेन्द्रः अग्निम्या गर्वन्दरे विरूपात्तारावनिर्घस्तूना भवन्तु ओम शान्तिः अथ दधिस्नानम् हर नमः पार्वतीपते हर महादेव ओम दधिक्रावण्णो अकादिशम् ज्येष्णो रस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगं चिदालिषत् दध्नास्नवयामि ओम धरिक्रावण्णो अकादिशम्
जिष्णोरस्तवाजनः सुरभिनो मुखागरप्रणयो संसितार्षत् दध्नास्नवयामि रविस्नानानन्तरे शुद्धोदकस्नानम् ॐ यासागम् राजावरणो याजमध्ये सत्याकृतवत्सन्धनानाम् मधुश्चतश्चो यापावकास्तार आपजग्रस्यो न भवन्तु ॐ शान्तिः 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 ॐ अथ आज्य मधु शत्रोदकस्नानम् हर नमः पार्वतीपतये हर महादेव ॐ शुक्रमजर्ज्योते रजते ज्योते देवोऽवस्तविदोः पुनः तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मभिः आज्येन स्नपयामि ॐ मधुवातारुतायते मधुक्षरन्दसिन्धवः माध्वेर्नः सन्तोषसुधेः मधुनक्तमतोषधे मधुमत्पात्वकम् रजः मधुज्जोरस्वनपितः मधुमान्नो वनस्पधर्मधर्मागम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः मधुना स्नपयामि ॐ स्वादस्तवत्सदिव्याय जन्मने स्वादरिन्द्राय सहवे सुनाम्ने स्वाधर्मित्राय वरुणाय वायुवे बृहस्पतये मधुमागमदाभ्यः शर्त्रया स्नपयामि ॐ शान्तिः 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 ॐ ततः शुद्धोदकस्नानम् यासाम् देवादिकृण्यते पश्चिम्याम् अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् प्रयसोन्दन्ति शुक्रास्तान आपजग्रस्यो न भवन्तु ॐ शान्तिः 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 ॐ अथ गन्धोदक पुष्पोदक भिल्लोदकस्नानम् ॐ गन्धद्वाराम् दुरादर्श नित्यपुष्टाङ्गधीशनीम् ईश्वरेकम् सर्वभूतानाम् ताविहोपक्वहे श्रियम् दिव्यगन्धम् समर्पयामि गन्धद्वारान्दरादर्श नित्यपक्षाञ्जलिजनीम् ईश्वरेकम् सर्वभूतानाम् ताभिहोपक्वहेत्रम् गन्धोदकेन स्तपयामि योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावः पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति ॐ नमो व्रातपतये नमो गुणपतये नमः प्रपदपतये नमस्तेस्तु लम्भोधराय विद्यविनाशिने एकदन्ताय शिवसुताय श्री वरदमूर्ते नमो नमः महागणपतिर्मय बिल्वोदकस्नानम् समर्पयामि ततः शुद्धोदकस्नानम् ॐ ददङ्कलशारादङ्कलशे अम्बपूर्णकलशमादाय कलशम् गन्धाक्षतः पत्रः पुष्पैः अभ्यर्च्य ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्रसितो ब्रह्मा मध्ये मातृगुणाकृतः कृशो सागरसर्वे सप्तद्वीपा वसुन्धरः ऋग्वेदो अथैर्वेदो सामवेदो अथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम् समाश्रिताः आयान्तु देवताः पूजयार्थम् धृतक्षयकारकाः ॐ गङ्गे यमुने चैव कृष्णे गोदावरी सरस्वते नर्मदे सिन्धुकावेरी जले सुन्दरनेकरो तज्जलेन गायत्री मन्त्रेण प्रोक्षेत् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ आपोर्षत्रसामतं ब्रह्मा भूर्भुवस्वरम् आत्मानं प्रोक्षेत् अपवित्रपवित्रो वा सर्वावस्थां गतोऽपि वा स्मरेत् पुण्डरीकाक्षम् सभाख्याभ्यन्तरशुचिः शुचीव शुचीव शुची भव ॐ शङ्कार्चनं कुर्यात् शङ्कस्य गन्धाक्षतः पत्रः पुष्पैरभ्यर्च्य शङ्खमूले परब्रह्मणमावाहयामि शङ्काग्रे सरस्वतीमावाहयामि गङ्गस्य वर्णमावाहयामि ॐ इमं मे वर्णामध्याचमणया रामसराजके ब्रह्मणः दत्त्वाय मदादशात् प्रवशेः वर्णममावाहयामि ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ पाञ्चन्याग्नि भामानन्दं तन्नो शङ्खः प्रचोदयात् ॐ शङ्कोदकेन पूजा द्रव्याणि प्रोक्षेत् ॐ पवमानस्ववर्जनः पवित्रेण विचर्षणे यः पूजा सुपुनातमः पुनन्दमनमहोदय पुनन्दु विश्वायवः जातवेदः पवित्रवत् पवित्रेण पुनाहिम शुक्रेण देवदीध्यते अग्ने कृत्वा कृतवं वृण यस्ते पवित्रमस्तुषे अग्ने विरुणमन्तर ब्रह्मदेन पुनीमहे उभाभ्यान्ते वृणः
वैश्वादेवी पुनति देव्यागाहादे यस्यै पत्नीतो वैश्वानरो भीम्रागुणादो वासप्राणेनेश्वरमयो भोः ज्यावा पृथिवी पयसापयोभिः ऋतावरे यज्ञेवा पुनीदां मृगदस्तभिः वशिष्ठे दर्भिः अग्ने दक्षे पुनायम येन देवा अपनतः येनापो दिव्यशः तेन दिव्येन ब्रह्मण इदं ब्रह्मपुरीमहि सोमसुस्ता वर्णासमीच्या नमो राजा ब्रह्मणादि जातवेदः भोज्यन्तं माधुः ॐ शान्ति शान्ति शान्तिः ॐ ध्यानम् ॐ गणानान्त्वा गणपतिगं भवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिविश्वेतसादनम् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ भोः महागणपतिमावाहयामि ॐ भुवः महागणपतिमावाहयामि ॐ सुवः महागणपतिमावाहयामि ॐ भूर्भुवस्सुवः महागणपतिमावाहयामि महागणपते नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि महागणपते नमो नमः आवाहनं समर्पयामि आवाहनानन्तरं प्रथमेन शुद्धोदक स्नानम् ॐ हर नमः पार्वतीपतये महादेव ॐ आपोहिष्ठमयो भुवः यो वश्वनोदः तस्मारङ्गमनपवो यक्षयागन्वः आपो जनयराजनः शुद्धोदकस्नानं समर्पयामि ॐ क्षीरोदकस्नानम् हर हर नमः पार्वतीपते हर महादेव जय बोलो गणेश महाराज की ॐ आप्यायस समेतत विश्वतः सोमरश्मिम् भवावाचसङ्गते ॐ क्षीरेण स्नपयामि ॐ शान्तिः ॐ क्षीरोदकस्नानं समर्पयामि क्षीरोदकस्नानानन्तरे शुद्धोदकस्नानम् ॐ हिरण्यवर्णश्रुतिभावकाः यासुरातः गणपो यासुरेन्द्रः अग्निम्याधरवन्दरे विरूपात्तारामनिर्गस्तूना भवन्तु ॐ शान्तिः अथ दधिस्नानम् हर नमः पार्वतीपतये हर महादेव ॐ दधिक्रावण्णो अकादिशम् ज्येष्णोरस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितादिशत् दध्नः स्नपयामि ॐ दधिक्रावण्णो अकादिशम् ज्येष्णोरस्तस्य वाजिनः सुरभिनो मुखागरत्प्रण आयोगम् चितादिशत् दध्नः स्नपयामि दधिस्नानानन्तरे शुद्धोदकस्नानम् ॐ यासागम् राजावरणो यादिमध्ये सत्याग्रहपक्षम् जनानाम् मधुश्चतश्चो यापावकास्तार आपजग्रस्यो न भवन्तु ॐ शान्तिः ॐ अथ आज्य मधु शत्रोदकस्नानम् हर नमः पार्वतीपतये हर महादेव ॐ शुक्रमजर्ज्योते रजते ज्योते देवो अवस्तमितो पुनः तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मभिः आज्येन स्नपयामि ॐ मधुवातारुतायते मधुक्षरन्दसिन्धवः माध्वेर्नः सन्तोषसुधेः मधुनक्तमतोषधे मधुमत्पात्वकम् रजः मधुज्जोरस्वनपितः मधुमान्नो वनस्पतिर्मधुर्मागम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः मधुना स्नपयामि ॐ स्वादत्ववत्सदिव्याय जन्मने स्वादरिन्द्राय सहवेतुनाम्ने स्वादर्मित्राय वरुणाय वायुवे बृहस्पतये मधुर्मागमदाभ्यः शर्करया स्नपयामि ॐ शान्तिः ॐ
ततः शुद्धोदकस्नानम् यासाम् देवादिकृण्यते पश्चिम्य अन्तरिक्षे बहुधा भवन्ति याः पृथिवीम् वैसोन्दन्ति शुक्रास्तान आपतिभ्यो न भवन्तु ॐ शान्तिश्शान्तिश्शान्तिः ॐ अथ गन्धोदक पुष्पोदक भिल्लोदकस्नानम् ॐ गन्धद्वाराम् दुरादर्श नित्यवष्टाङ्गरीषणीम् ईश्वरेकम् सर्वभूतानाम् ताविहोपक्वहे श्रियम् दिव्यगन्धम् समर्पयामि गन्धद्वाराम् दुरादर्श नित्यवक्षाञ्जलीषणीम् ईश्वरेकम् सर्वभूतानाम् ताविहोपक्वहे श्रियम् गन्धोदकेन स्तवयामि योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावः पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति ॐ नमो व्रातपतये नमो गुणपतये नमः प्रबलपतये नमस्तेस्तु लम्भोधराय विद्यविनाशिने एकदन्ताय शिवसुताय श्री वरदमूर्ते नमो नमः महागणपतिर्मया बिल्वोदकस्नानम् समर्पयामि ततः शुद्धोदकस्नानम् ॐ